या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। शुक्लां ब्रह्मविचारसारपरमाम् आद्याय जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदाम् जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। येनाक्षरसमाम्नाय महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेषां स्वागतं करोमि। सम्प्रति सार्वधातुक प्रत्ययानां प्रक्रियाणां विषये वयम् अस्माकम् अध्ययनं कुर्मः। गतवर्गे भूसत्तायाम् इति धातुं स्वीकृत्य चतुर्षु लकारेषु तेषां प्रत्ययः अस्माभिः निर्मितः। तस्मात् पूर्वं यैः जनैः कापि शङ्का अस्ति तत् प्रष्टुं शक्नुवन्ति, परन्तु तस्मात् पूर्वं प्रत्ययानां विषये किञ्चित् वक्तुम् इच्छामि। यथा भवन्तः वारं वारम् अहं वदामि प्रत्ययः पित् अस्ति अपित् अस्ति, तस्मिन् विषये मया पूर्वम् उक्तमासीत्, परन्तु पुनः एकवारं पाठयामि, यतोहि सर्वेषां वयं प्रक्रियां यदा वयं प्रारम्भं कुर्मः एतस्य ज्ञानम् अपेक्षितमस्ति। अनेन पुनः एकवारम् अहं पित् प्रत्ययः अपित् प्रत्ययानां विषये पाठयितुम् इच्छामि। तर्हि एकवारम् अहं शेर् करोमि। प्रकृति द्विधा भवन्ति, यतोहि भवन्तः सर्वे जानन्ति धातुः प्रातिपदिकं च। या क्रिया दर्शयति सा धातु, या क्रिया न दर्शयति सा सप्रातिपदिकम्। यतोहि वयं तिङन्तानाम् अभ्यासं कुर्मः, अतः वयं तिङन्तानाम् एव तस्मिन् एव यत् किमपि भवति तस्य चर्चां कुर्मः। धातुषु अथवा धातुभ्यः प्रत्ययः विधीयते। त्रिधा प्रत्ययः विधीयते: सनादि प्रत्ययः, कृत् प्रत्ययः, विकर्ण प्रत्ययः तथा च तिङ् प्रत्ययः। चतुर्विधा प्रत्ययः विधीयते। सनादि प्रत्ययः धातुभ्यः अपि विधीयते, पुनश्च प्रातिपदिकेभ्यः अपि विधीयते, परन्तु सर्वदा नूतनानां धातूनाम् एव निर्माणं भवति। कृत् प्रत्ययः यदा धातुभिः सह विधीयते तर्हि सर्वदा नूतनानां प्रातिपदिकानां निर्माणं भवति। When a कृत् pratyaya is added to a dhatu, the result is always a new प्रातिपदिकम्। पुनः तेन सह वयं सुप्रत्ययस्य योजनेन नाम शब्दरूपाणां निर्माणं कर्तुं शक्नुमः।
यथा पूर्वम् अस्माभिः दृष्टं प्रत्ययानां विभागं वयं कर्तुं शक्नुमः द्विविधम्। सार्वधातुकप्रत्ययः, आर्धधातुकप्रत्ययः। किं नाम सार्वधातुकं? पाणिनिना सूत्रं दीयते तिङ्क्षित् सार्वधातुकम् इति। ये प्रत्ययाः तिङ् प्रत्ययाः सन्ति, ये प्रत्ययाः षित् प्रत्ययः सति, इत्युक्ते येषां तालव्यषकारस्य इत्संज्ञा भवति, ते प्रत्ययाः षित् भवन्ति। अनेन सार्वधातुकसंज्ञकाः सन्ति। पुनश्च एते प्रत्ययाः अपि द्विधा भिद्यते। पित् प्रत्ययः तथा च अपित् प्रत्ययः। सामान्यरूपेण यस्मिन् पकारस्य इत्संज्ञा भवति ते पित् प्रत्ययाः भवन्ति। यस्मिन् पकारस्य इत्संज्ञा न भवति ते अपित् प्रत्ययाः सन्ति। चतुर्षु लकारेषु वयम् 18 प्रत्ययानां भवति। चतुर्षु लकारेषु परस्मैपदी आत्मनेपदी मिलित्वा 18 प्रत्ययः इंटू 4 तर्हि 270 प्रत्ययाः सन्ति। परन्तु लोट् लकारे तात् इति प्रत्ययः द्विवारम् आगच्छति। अनेन 74 प्रत्ययाः भवन्ति। पुनश्च भवन्तः सर्वे द्रष्टुं शक्नुवन्ति खलु? आं महोदय। आं महोदय। आं महोदय। अस्तु, तर्हि अत्र सनादिकृत विकरण प्रत्ययः एते यत्र यत्र शप् शकारस्य इत्संज्ञा भवति से सर्वे षित् प्रत्ययाः सन्ति। षित् मतलब सार्वधातुक प्रत्ययः, तिङ् मतलब सार्वधातुक प्रत्ययः। परन्तु पाणिनिना किम् उक्तं? केवलं चतुर्णां लकाराणाम् एव सार्वधातुक संज्ञा दीयते। केन कारणेन? यतोहि अन्येषां लकाराणां केचन लकार प्रत्ययः अपि सन्ति। यथा स्यत्यासि लुटोः च्लीलुङि, तथा च लिट् च तथा लिङ्गाशिषि इत्यनेन सूत्रेण एते लकाराणाम् आर्धधातुक संज्ञा दीयते। तर्हि केवलं लट् लोट् लङ् तथा विधिलिङ्ग् लकारः एव सार्वधातुक संज्ञकाः भवन्ति। इदानीम् अत्र पश्यन्तु, गुणकार्यं गतवर्गे गुणकार्यविषये अस्माभिः अधीतं। कदा भवति कदा न भवति? गुणकार्यं भवति यथा पित् प्रत्ययाः सन्ति। पित् प्रत्यय यत्र यन्तिमे पकारस्य हलन्त्यमिति सूत्रेण इत्संज्ञा भवति तेव पित् प्रत्ययाः भवन्ति। उदाहरणत्वेन यदा वयं वदामः तर्हि शप् अस्ति, तिप् अस्ति, मिप् अस्ति, सिप् अस्ति, तस्मिन् पकारस्य इत्संज्ञा जाता। अनेन एते प्रत्ययाः पित् प्रत्ययाः भवन्ति। अस्तु, परन्तु तिङ्क्षित् सार्वधातुकम् अत्र पश्यन्तु, 74 प्रत्ययाः लकाराणां तिङ् प्रत्ययाः सन्ति, सार्वधातुक लकाराणां। 7 विकरण प्रत्ययाः सन्ति, सप् शन् श्नु श्ना श श्नम् एते षित् प्रत्ययाः सन्ति। 9 कृत् प्रत्ययाः सन्ति, शत्रु शानच् शानन् चानश् खश् श एष षध्यै षध्यैन् एते कृत् प्रत्ययाः सन्ति। एतेषु 94 प्रत्ययाः भवन्ति। एतेषु 90 प्रत्ययाः भवन्ति। एतेषु केवलं 14 प्रत्ययाः पित् भवन्ति, अन्ये 76 प्रत्ययाः अपित् भवन्ति। Only 14 pratyayas are out of 90. These 90 pratyayas are pit pratyayas, and the rest are apit pratyayas. So what we have done, what we conclude that
When there is a pit pratyaya, we have a gun karyam. When there is an apit pratyaya, we are not doing any gun karyam. We are not getting any gun karyam. Okay. Now, pit pratyaya api dvida bhidyate. Ajadi pit pratyaya, haladi pit pratyaya. Ani avo am, am, ऐ आवहै आमहै शप्. भवतां मनसि कदाचित् एषः प्रश्नः स्यात्, शप् इत्युक्ते षकारः अस्ति, तर्हि हलादि प्रत्ययः स्यात्, केन कारणेन अजादि इत्यस्य नाम्ना क्रियते. परन्तु अत्र षकारस्य संज्ञा जाता, पकारस्य संज्ञा जाता, केवलम् अकारः एव अवशिष्यते. अनेन अजादि पित् प्रत्ययेषु अंतर्भूतः अयं प्रत्ययः. तो हलादि पित् प्रत्ययः तीसिमि तु तस, षट् प्रत्ययः एव हलादि पित् प्रत्ययः. तीसिमि तु तस. नमस्ते महोदय. धातु प्रत्यय, can you show that again? Just scroll up, please. तत्र तिङ्ग प्रत्ययः 14 plus 4 2. It is not Plus 18. 18 into 4 plus 2. Plus 2 क्या है? जो लोट लकार में तात प्रत्यय आता है ना, हाँ ठीक है. तात दो बार यूज होता है. वाला. अच्छा अच्छा, धन्यवाद. यह प्रत्ययः पित् नास्ति, स अपित्. सार्वधातुकम् अपित् इति सूत्रेण ङित्वद् भवति. गतकक्षायाम् अस्माभिः चर्चा कृता, किं नाम पित्, किं नाम अपित्, किं केन कारणेन गुणवृद्धि न भवति. भवन्तः सर्वे उक्तवन्तः सार्वधातुकम् अपित् इति सूत्रेण गुणकार्यं न भवति. परन्तु इदं सूत्रं किं वदति, ये प्रत्ययाः अपित् सन्ति ते एव ङित्वद् भवति. यदा ङित्वद् भवति, ङिति च इति सूत्रेण गुणवृत्तेः निषेधः भवति. अवगम्यते वा? मैथिली भगिन्याः पुनः एक प्रश्नः आसीत्. पुनः कक्षायां मया मुद्रणम् अहं श्रुतवान्. भव इति अङ्गम् अस्माभिः निर्मितम् आसीत् खलु. तत्र यदा वकारादि मकारे प्रत्यये परे आमि आव इति लिखितमासीत्, भवत्याः प्रश्नः आसीत्, भव इत्यस्मिन् वकारः अस्ति, तेन कारणेन वा प्रत्यय रङ्गस्य परिवर्तनं भवति, अथवा आमि मकार वकारादि प्रत्ययेन कारणेन परिवर्तनं भवति. So the answer will be, once the ang is defined, anga is an adanta anga. Then whatever is happening is because of the makaradi vakaradi pratyaya, not the anga. So when we have an ato dirgho yayi, yayi pratyaya santi, yayadi pratyayah bhavanti, etena karanena angasya dirghatvam bhavati. भव इज ए अंग, वकारादि मकारादि प्रत्यय अस्ति, मी वह मह लट लकारे, अनेन भवामि भवावह भवामः. यदा वकारः नास्ति, यकारः अस्ति, नयामि नयावह नयामः. अस्तु. कदाचित् तस्मिन् समये अहं सम्यक् रीत्या अवगन्तुं न अशक्नवं यत् मैथिली भगिन्याः प्रश्नः कः. अनेन पुनः पुनः मुद्रणं मया श्रुतम्. इदानीम् अजादि प्रत्ययः, पित् प्रत्ययः, हलादि पित् प्रत्ययः. इदानीं पश्यन्तु, केवलम् परस्मैपदीषु तिप् तस् झि अत्र इदानीं अवगन्तुं शक्नोति वा, कस्मिन् कस्य लकारस्य प्रत्ययः अस्ति अत्र? इदानीं पश्यन्तु महोदय.
वद। पठ पठ अपि पठामि पठाव पठाम एव भवति। आनि आव आम is what the pratyayas. So is the I mean there is how is it different is what my question is. Thank you. Okay. So patha is an akara adantanga and ani is an ajadi pratyaya. Ham. अस्तु देन् अकसवर्णे दीर्घ इत्युक्ते सवर्ण दीर्घ सन्धि भवति। आमाम् पठानि आमाम् पठाव पठाम। पठाम आम्। अस्तु, परन्तु भवत्याः मैथिली भगिन्याः प्रश्नः अन्यः आसीत्। बिकास् देर् इस् ए वकार इन् द भव भवति भव वी आर् डूयिङ्ग् द दीर्घ आफ् द अंग टू भवा। Had it been the case, it would have been in all 18 and in 18 into 4 pratyayas rupas, not only in case of Uttam Purusha, because Makara is constant. आम् महोदय। धन्यवाद। So अजादि पित सार्वधातुक प्रत्ययः आनि आव आम ऐ आवहै आमहे and shap, and हलादिपित सार्वधातुक प्रत्यय तीसिमि तु तस। इदानीम् अस्मिन् सर्वे वीडियो उद्घाटयन्तु, काम् आह्वयामि। कामेश्वरी बाला महोदय, इदानीम् अन्तिम तस इति प्रत्ययौ कस्य लकारस्य स्तः? कामेश्वरी महोदय, तस प्रत्ययः सा ता प्रत्यय पटस ಇಲ್ಲ No, these two pratyayas ta and sa belongs to which pratyay, which lakara? लङ् लकारः भवत्याः नाम कामेश्वरी बाला अस्ति वा? रामः इस् प्रथमा विभक्ति रामः तदेव न भगिनि, अत्र स इति प्रत्यय अस्ति, सु प्रत्यय नास्ति। अत्र धातुना सह प्रत्ययानां योजनं भवति खलु। सार्वधातुक प्रत्ययानां वयं रूपाणां निर्माणं कुर्मः, न तु प्रातिपदिकानां। राम अधिकं सु रामः इति प्रातिपदिकस्य रूपाणि निर्मिते, परन्तु अत्र तु धातूनां रूपाणां निर्माणं कुर्मः। तर्हि तस इति प्रत्ययौ कस्मिन् लकारे विद्यमानौ स्तः? न जानामि न। उमा एच् महोदय। न महोदय। पद्मावली भगिनी। एकनिमिषम् अहं ददामि। अन्म्यूट् भवन्तु पद्मावली भगिनी। लङ् लकारः महोदय। उत्तमं। लकार वक्तुं शक्नोति वा प्रत्ययः लङ् लकाराणां? दृष्ट्वा न वक्तव्यम्, दृष्ट्वा। अस्तु, एतावत् पर्यन्तं प्रत्ययः मनसि स्यात् खलु, कण्ठस्थीकरणीयम्। आनि आव आम ऐ आवहै आमहे कस्य लकारस्य प्रत्ययः सन्ति? पठानि पठाव पठाम आनि आव आव लोट् लकारस्य। अस्तु अस्तु, कार्तिक महोदय, केन कारणेन एते प्रत्ययाः पित् सन्ति? आनि आव आम ऐ आवहै आमहे, केन कारणेन? अहं वदामि। आनि आव आम इति सार्वधातुकप्रत्ययः। ओके, आनि आव आम, दिस् इस् सूत्रं। अन्यत् कोऽपि मा वदतु।
No, no, no. Dushtva No, nav. I'm just requesting everyone not to talk when you are talking. That's all. I'm stopping you. Ani Please iti. continue. Yeah, ani iti. It comes in mip pratyaya. So it becomes the pit pratyaya. Ani. But ava ama iti dvavapi. They don't come under the pit pratyaya, but because of the other sutram, it becomes the pit pratyaya. Now, which sutram is that? Tell it. No. Let me finish with Kartikeya Mahoday. He knows. I studied, sir. I just have to remind him. That's all. अहं बहुवारं पठितवान् इदानीं सम्यक् न अस्तु, चिन्ता मास्तु. लक्ष्मी महोदय भवती वदतु. आट् उत्तमस्य पिच्च. उत्तमम्. आड् उत्तमस्य पिच्च इति सूत्रेण लोट् लकारस्य सर्वे उत्तमपुरुषस्य प्रत्ययः पित् भवन्ति. यतोहि आत्मनेपदी प्रत्ययेषु कोऽपि प्रत्ययः पित् नास्ति खलु. परन्तु अनेन सूत्रेण सर्वे उत्तमपुरुषस्य प्रत्ययः परस्मैपदीनां तथा आत्मनेपदीनां प्रत्ययः पित् भवन्ति. अवगच्छन्ति वा? Hope there is no confusion now. लोट् लकारे एव लोट् लकारे एव आनि आव आम ऐ आवहै आमहे षट् प्रत्ययः लोट् लकारस्य उत्तमपुरुषस्य पित् भवति. आं महोदय, धन्यवादः. When you ask a question, I am not able to give you immediate answer. नमस्कारः महोदय, क्षम्यतां. नमस्ते. वदामि अहं. Can you explain that सूत्रं महोदय once? आड् उत्तमस्य पिच्च. आम्. When लोट् लकार मध्यम उत्तमपुरुष प्रत्ययेषु आड् उत्तमस्य पिच्च इति सूत्रेण आट् आगम भवति. सो आकारस्य आगमः कीदृशः आगमः? तित् आगमः. ओके. सो तित् आगमः प्रत्ययस्य आगमः कृतः, प्रत्ययस्य विधानं कृतं. सो प्रत्ययस्य यदा विधानं कृतं तर्हि तस्मात् पूर्वम् एव स आगत्य तिष्ठति. सो आनि आव मेर्नि इति सूत्रेण वयं मिप् प्रत्ययस्य नि कृतवन्तः खलु. मेर्नि इति सूत्रेण नि तथा तस्मात् पूर्वम् आ इति अस्माभिः स्थापितम्. आनि तत्र नि वह मः आनि आव आम. एंड उत्तमस्य सर्वे प्रत्ययः पिच्च. He has not specified whether it is a parasmaipadi or atmanepadi. Ad uttamasya picha. Uttama purushasya sarve pratyayah pit syuhu iti Paninina uktam. Avagatam. He could have said uttamasta pischa. That is why the art is iti. Because he wanted to put an akara just before that. Okay. He never placed even in half a matra here and there. No, he not even waste half a matra here and there. So by putting an art, he has said akarasya agamaha, and tit is a marker where to put. When you are putting an akara, I can put it after mi pratyaya, ni and a, or before ni and a. Yes. So where to put? So he is telling by the same sutra, you have to make an agama of akara at the same time where the akara is to be placed. And uttamasya means definitely uttam purushasya pratyayasya. Yada pratyebhya vidhanam bhavati, tari tasmat purvam tit pratyayah purvam agacchati karantu adyantau takitau iti sutrena. तो पूर्वम् आगच्छति. यदा कित् प्रत्ययः अस्ति तर्हि अनन्तरम्. इदानीम् अवगतम्? अस्तु. तर्हि गुणकार्यम् इदानीं पश्यन्तु. अत्र यत्र रक्तवर्णे यत्
इंगितमस्ति ते सर्वे पित् प्रत्ययाः सन्ति। अत्र लट् लकारे केवलं परस्मैपदीषु ति सीमि एते पित् प्रत्ययः, एकवचने ति सीमि पिप् सिप् मिप् यतो अस्मिन् पकारस्य इत्संज्ञा भवति। सो इन् द लट् लकारे केवलं ति सीमि out of 18 pratyayas, out of 9 pratyayas, only these first 3 pratyayas are called pit pratyayas. Lot lakare tu, not tat. तातंग के लिए हम लोग कौन सा सूत्र पढ़े थे? कौन बोलेगा? याद है किसी को? प्रत्यादेश में हम लोग ने पढ़े थे तातंग आदेश होता है, कहाँ पर होता है, कैसे होता है? Lot lakara comes no sir. I know that. That's what I've told you. Lot lakare अस्माभिः पठितम्, परन्तु सूत्रस्य नाम मनसि अस्ति वा? सूत्रस्य नाम आशीष सूत्र। चलो आई स्टार्टिंग करता हूँ। तुह्यो तातंग आशिषि अन्यतरस्याम, तुह्यो तातंग आशिषि अन्यतरस्याम। तू और ही प्रत्यय के स्थान में तातंग प्रत्यय मतलब तात प्रत्यय आता है आशिषी रूप में ऑप्शनली। वाह! तो तात प्रत्यय यहाँ पर दिखने को मिलता है। इदानीं लंग लकारे प्रत्यपश्यतु त स एंड अम। यत् मया पृष्टं कामेश्वरी भगिनीं सर्वेषां त एंड स प्रत्यय आर इन द लंग लकारे। विधिलिङ् लकारे कोऽपि प्रत्ययः पित् नास्ति। अस्तु, अवगम्यते खलु? विधिलिङ् मध्ये तिप्तस्ति एव we are bringing तिप्तस्ति। हाँ, पर तस्य आदेशाः भवन्ति न, आदेशाः भवन्ति खलु तत्र। ओके महोदय। Then there is an agama of yasut agama. Yasut will be apit pratyaya makes it apit. And atra siyut agama. Know the sutram of yasut? Yes. Yasut parasmai padeshu ngiccha. So yasut agama parasmai padeshu bhavati कीदृश भवति? गिच्च। So गीतवत् भवति। यदा गीतवत् भवति तर्हि अपित् भवति। Forgotten. No, you should not. I'm continuing with the same thing and you are getting everything, forgetting everything. No, the last part I have forgotten. नहीं, सबका कान पकड़ करके बढ़ाना बेटा सबको। ओके, अस्तु तर्हि तीतः अन्ति सीतः तः मी वह मह शून्यता तमत आनि आव आम ऐ तू ता तामंतु ही तात। This is anadantanga. Okay, this I am confused. So तीत अन्ति सीतः तः मी वह मह ते इते अन्ते से इथे द्वे ए वहे महे तू तात तामंतु शून्यता तम त आनि आव आम। Why it is शून्य? Can anyone say? विसर्गः भवति। No, विसर्ग भवति तो विसर्ग स्यात् अत्र, तो विसर्ग नहीं है। मैंने तो एकदम लोट हो गया। भव है, इसमें भवः तो नहीं है। पठ कारणेन तत् पठतु पठतात् पठतां पठन्तु पठ पठतात् पठतं पठत पठानि पठाव पठाम पठ कारणेन पठ शून्यम। नहीं, पठ के बाद में लकार चला कहाँ गया? पठतु है, पठतात है, लेकिन इसमें खाली पठ है और पठतात है।
लोपः भवति मध्यम महोदय। पुरुष में लोपः पटः न, मध्यमे पुरुष में पट पठतात् पठतम पठत न। हम तो वही बोल रहा है, लोग चला कहाँ गया? महोदय मध्यम पुरुष में लोप होता है। हाँ होता है, लेकिन कोई किसको मालूम है कैसे होता है? सिर्फ धातु सूत्रम ही वही लोपः है ना भवति। महोदय। इसमें सबसे सूत्रमेव पहले सूत्रम नहीं, सब सूत्र भूल जाते हैं तो कैसे चलेगा? सबसे पहले है से हरे लोपः पिच्च इति मनसि अस्ति एव। अतो से हे ही। लोपः इति मनसि हाँ, अस्ति। आप पहले अतो है तो बाद में आएगा, पहले इसको ही तो लगाइए। पहले से हरि पिच्च, सबसे पहले सी को ही आदेश होता है, देन अतो है सूत्र से अदंत अंग के बाद उसका लोप होता है। ये दोनों आपको लिंक करना पड़ेगा, खाली अतो है करने से तो लोप होता है मालूम है, लेकिन ही आया कहाँ से? ये तो सी है, ही कहाँ से आया? शैर्य पिच्च सूत्र से इसको ही आदेश हुआ और बाद में ही को लोप किया। और कब किया? अदंत अंग में। अस्तु। चलिए हम लोग फिर से अभी भव जो लास्ट में हमने भू सत्तायाम जो धातु बनाया था उसका एक बार फिर से रिवीजन कर लेते हैं। इसमें किसी को डाउट है तो एक एक करके आप बोलते जाइएगा। भू धातु अस्माभिः स्वीकृतम, मम विवक्षा भू धातु। आदौ किं करणीयम्? भू सत्तायाम इति धातुः मया स्वीकृतः। अनेन भूवादयो धातवः इत्यनेन धातु संज्ञा क्रियते। यावत् धातु संज्ञा न क्रियते तावत् पर्यन्तं प्रत्ययानां योजनम् अपि न भवति। धातु संज्ञा क्रियमाणे सति वयं यदा सत्वादिकार्याणि अथवा इत् संज्ञा धातु प्राप्नोति वयं तत्कार्याणि वयं कुर्मः। अस्मिन् धातौ इति नास्ति, तर्हि अग्रे गच्छामः। भू प्लस लट्, लट् लकारस्य तः वयम् आरम्भं कुर्मः। अनेन भू प्लस लट् साक्षात् प्रत्ययः कदापि न विधीयते। सो आदौ लट्, लट् स्थाने तिप्तज्जि सिप्तस्थ इति सूत्र आदेशः अष्टादश प्रत्ययः विधीयन्ते। तेषु प्रत्ययेषु मम का विवक्षा अस्ति तम प्रत्ययम् अहं स्वीकरोमि। प्रथम पुरुष एक वचन टिप् प्रत्ययः मया स्वीकृतम्। इयं मम मनसा मम विवक्षा अस्ति। इदानीं यदा भू प्लस टिप् इति कृतं तर्हि पुनः एका मम विवक्षा स्यात्, कर्तरि करोमि वा कर्मणि करोमि वा भावे करोमि। आदौ वयं कर्तरि करोमि, कर्तरिवाच्ये वयं कुर्मः। कर्तरिवाच्ये किमस्ति? क्रियापदं कर्तारम् अनुगच्छति। कर्मणि अस्ति चेत् कर्मम् अनुगच्छति। वयम् अत्र कर्तारम् अनुगच्छति इति मम विवक्षा। अनेन कर्तृवाच्यम्। Then the first utsarg sutra comes because of the sarvadhatu lakare कर्तरि शप् विकरणस्य योजनम्। यतोहि भूधातोः अथवा भ्वादि धातु गणे कोऽपि विकरणः न क्रियते। उत्सर्ग रूपेण कर्तरि शप् इत्यनेन शपः विकरण आगच्छति। Because default, this कर्तरि शप् is a default. कर्तरि वाच्ये शप विकरण comes by default, even if there is not so. Even if, for example, in the case of a divadi gana, Panini has specifically told divadibhya shan, tudadibhya sha, swadibhya shnu, rudhadibhya shna, kriyadibhya shna and churadibhya nich. परंतु अत्र भुवादिभ्य किमपि नास्ति। So by default कर्तरि शप्। इदानीं किं भवति? भू प्लस शप् प्लस टिप्। इदानीं
पकारस्यादौ शप् वयं स्वीकुर्मः। शपः कृते भू किमस्ति? मैथिली भगिनी, शपः कृते भू इति किम्? भू अङ्गम्। अङ्गं केन सूत्रेण आगच्छति? यस्मात् प्रत्ययविधिस् तत् प्रत्ययस्य अङ्गम्। मया लिखितमस्ति, पठित्वा वक्तुं शक्नोति? Between before the pratyaya. No, what I told you, that I have written in red line that you cannot forget yasmat pratyaya vidis tadadi pratyayengam. So shapah krute bhu iti anga sanya prapnoti. Astu? So first we do the anga sanya on anga karyam between bhu and shap. So yato hi ayam pratyayah shap pratyayah pit pratyayah asti. पुनश्च सार्वधातुक प्रत्ययः अस्ति। कथं ज्ञातवन्तः एवं सार्वधातुक प्रत्ययः? Because it comes in the left hand, it is a tip. No. हे भगवान, How to know it is a sarvadhatuka? Exactly. How? Hello, Ladesh. Shap, I am asking about the shap. How do we know it is a sarvadhatuk pratyaya? Sarvadhatukam. Punha Tingshit sarvadhatukam. Okay, this is a sutram, but how does this fit shap? Because if there is a it of pakarasya it atava pakarasya it sangya is a pit pratyaya. It doesn't matter whether it is a sarvadhatuk or shakarasya it is shit pratyaya. So that is why it is a sarvadhatuk pratyaya. Pakarasya it sangya, it becomes pit pratyaya. So this is a sarvadhatuka pit pratyaya. And then bo plus akara atikam. Please wait. So we have identified the pratyaya as sarvadhatuk pit pratyaya. Okay. Now what does the sarvadhatuk pit pratyaya do? Or basically ardhadhatuk sarvadhatuk pratyaya. What is the first sutra that comes in the anga karyam? Sarvadhatukayoho gunam bhavati. इगन्तङ्गस्य गुणकार्यं करोति। इदानीम् अत्र इगत अङ्ग अस्ति वा? अस्ति। कुत्र अङ्ग? वु अस्ति। अस्तु, इदानीम् अस्य गुण आदेशः क्रियते। कः वर्णः आगच्छति? वु सवर्णस्य ओ। तर्हि भू इत्यस्य भो आदेशः भवति। Actually not bhu, but u ityasya o adesha bhavati, anena bho iti रूपं सिद्ध्यति। इदानीं यः प्रत्ययः आसीत् शप्, तस्य प्रत्ययस्य शक्ति गच्छति। इदानीं स केवलं वर्ण एव। इदानीं वर्णकार्यं भवति, अरिङ्गकार्यं समाप्तम्। इतोपि अधिकम् अदन्त अङ्गे किमपि नास्ति। इदानीं कार्य समाप्तम्। इदानीं भो अ एंड टिप। एक सन्देहमस्ति, भो प्लस अ प्लस ति अत्र कुत्रापि अङ्गः न विधीयते। भो अस्ति खलु? भो तु अस्ति एव। कुत्र अस्ति? भो इति अङ्ग एव अस्ति। परिवर्तनं अभवत् न महोदय? भो परन्तु अङ्ग तु अस्ति एव। शप अत्र अ इति प्रत्यय अस्ति, परन्तु प्रत्ययस्य शक्तिः नास्ति। So he has lost the shakti of making any effect in the dhatu or the anga, because in the first time it make the conversion from bhu to bho, and then it lost the shakti. So तदेव भू इति प्रत्ययः तु अस्ति एव, प्रत्ययस्य शक्तिः नास्ति। इदानीं वर्णकार्ये वर्ण तु अस्ति, प्रत्यय इस् देयर, बहुत शक्ति नास्ति इदानीं। तत्र इदानीं स कोऽपि परिवर्तनं न कारयितुं शक्नोति, आम्, परन्तु प्रत्ययस्तु अस्ति एव।
It loses the title of pratyaya and it becomes a No, word. it is a pratyaya, but it loses the shakti or the strength to make any changes Astu. Yes. to the anga. Yes. Okay. Clear. So bho and which sandhi? Bho and ukarah. So, yeah, Ito yava yava. Yantavanta. Yantavanta. Yantavanta desha se. Bho plus ava plus a plus Plus ti. ti. तर्हि भवति इति प्रथम पुरुष एकवचने अत्र अंगम कः अत्र अस्ति अंगम इति भव इति अंगम Am. कीदृशः अंगम कीदृशम् अंगमयम् Adantangam. अदन्ताङ्गम् Adantangam. अदन्तम् Angam. Bhava अजन्त plus तो अस्ति Bhava अजन्त plus तो अस्ति एव परन्तु तस्मात् अपि स्पेशली अदन्ताङ्गम् ह्रस्व अकारान्त अङ्गम् अदन्ताङ्गे किं भवति इदानीम् अन्य किमपि कार्यमस्ति वा इत्थं सूत्रद्वयम् अस्माभिः द्रष्टव्यं खलु इदानीं प्रत्ययस्य योजनं कुर्मः अदन्ताङ्गे यतोहि तिप् प्रत्ययः अस्ति सापि सार्वधातुक पित् प्रत्ययः सः अपि गुणकार्यं अदन्तं। कारयितुं शक्नोति खलु यदा तत्र भू इत्यस्य स्थाने भो अथवा भव इत्यस्य स्थाने भू अस्ति तत्र तस्मिन् परिवर्तनं भावयितुं शक्नोति यदा चिनोति सो चीत् धातु ची चयने इति धातु तर्हि तत्र श्नु प्रत्ययान्त आगच्छति श्नु तर्हि चिनु चिनु इति रूपं भवति सो एंड उ ची एंड नु now the tip comes which is making a change to the ukaranta which is igantanga chinu so the tip becomes so tip sip and mip have the rupam as chinoti chinoshi chinomi That's a Shroti. but what about the other chinuthah chinutha चिन्वामि चिन्वावः so it doesn't affect महोदय गुणं निषेधक भवति but tip sip mip गुणं कार्य करोति अन्य गुण कार्यं न करोति so that is what I was trying to explain here it is chinoti and here it is chinutah here it is chinoshi and it is chinuthah there is no chinothah because it is an adant it is an git pratyaya abit pratyaya so why I took this example is so not even because only shab when is there then only the gun karya will happen but the tip pratyaya which is also a pit pratyaya and sarvadhatuk pratyaya it also affects the gun karyam but here it is an adantanga so we don't have to worry about the gunkaryam. When we do the anadantanga, then if it is an igantanga, then it will affect the gunakaryam. Tari bhavati, bhavataha, bhavanti. Atra anayoho madhye ato gune iti pararupa sandhi bhavati. अवगच्छन्ति वा अतो गुणे मया वारं वारम् उल्लिखितं भवसि भवथः भवथ भवामि भवावः भवामः अत्र वकारस्य अत्र अंगे वकार अस्ति एतेन कारणेन किमपि परिवर्तनं न भवति परन्तु प्रत्ययस्य आदौ मकार वकारः अस्ति अनेन अंगं दीर्घं भवति मी व म अनेन अत्र भव इत्यस्य भवा भवति भवामि भवावः भवामः So Mahodaya everywhere only the pratyaya affects gives here affect the here अतो दीर्घो यही यही मतलब जो यही प्रत्याहार से जो वर्ण से जो आगे है वो उसी के वजह से ये अदंतंग में चेंज होगा यदि यही प्रत्याहार में नहीं होगा तो नहीं होगा यदि अजंत प्रत्यय यदि
अजादि प्रत्यय है तो उसमें नहीं होगा। जैसे भवानी करते हैं तो उसमें तो वो नहीं आएगा, आपको अतो दीर्घ हो यही नहीं आएगा इसमें। इदानीं तु ता तामन्तु शून्यतातंत आनि आव आम, भवतु भवतात् भवतां भवन्तु, पुनः अतो गुणे, भव भवतात् भवतं भवत, भवानि भवाव भवाम। अत्र पश्यन्तु अकसवर्णे दीर्घः, बिकॉज दिस इज नॉट अ न्ययादि प्रत्यय। आनि आव आम, दिस इज नॉट अ न्ययादि प्रत्यय। अनेन that ato dirgho yai doesn't come, and akasavarne dirgha it comes. Bhavani bhavav bhavama. Here the rupam, there is not change in the anga but the overall sandhikari. अवगच्छन्ति वा लोट लकारे? प्रश्नः नास्ति खलु? इदानीम् अत्र पश्यन्तु, भवतात् भवतात् अत्र अस्ति, झलां झषो अन्ते इत्यनेन भवताद् अपि भवन्ति। वयं यदा जष्ट्वसन्धिं पठामः तस्मिन् समये तस्य चर्चां कुर्मः। These are two rupas here, भवतात् and भवताद्। लंग लुपाणि, तो लुंग लंग लुंग षडुदातः, इससे आपको अट का आगम होगा। हलादि धातु में अट का आगम होगा और अजादि धातु में आट का आगम होगा। अकार कम्स बिफोर एन हलादि धातु एंड आकार कम्स बिफोर एन अजादि धातु और a स्वरादि धातु। This is the sutra is different, ad ajadinam. So there is a sutram for ajadi dhatu. Here it is sutram for haladi dhatu. So ataha agamaha. So why it is ataha agamaha? Akarasya agamaha, tit agamaha, anena angasya purvam tasya sthapanam bhavati. Tit agamaha. Sutram vadati va? कार्तिकेय महोदय अनम्यूट भवतु। महोदय सूत्रम टित कित मित सूत्र आगमः कुत्र कुत्र स्थापनीयम्? मिचन्त्यादि आद्यन्तौ टकितौ, आद्यन्तौ टकितौ, टित कितौ आद्यन्तौ टकितौ एंड मिदचोन्त्यात् परः। परः। अत्र अकारः मया स्थापितम् अत्र अङ्गस्य आदौ। अत्र इदानीं द्रष्टव्यं मया विधानं कुत्र अथवा केन क्रियमाणम् अस्ति। मैंने विधान तो किया कि इसको आठ आगम होगा, अट आगम होगा, लेकिन मैंने किसको किया? मैंने अंग को किया या प्रत्यय को किया? यदि अट आगम आठ आगम जो किया यहाँ पर, यहाँ होता है अंग को, और आठ उत्तमस्य पिच जो सूत्र से हम लोग ने आठ का आगम किया था वो प्रत्यय को आगम था, इसीलिए आनी आवो आम बैठा। तो यहाँ पर अंग के आगे में है, सो अभव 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 सब जगह पर होगा। समझ में आ रहा है? सिमिलरली यदा हम ईडागम हम लोग आगे पढ़ेंगे तो इकार का आगम होता, वो इट आगम होता है। वो किसको आगम होता है? वो प्रत्यय को आगम होता है। आर्ध धातु का सेठ वला देह सूत्र से आर्ध धातु जो लकार है उसमें जो वलादि प्रत्यय है उसको ईट का आगम होता है। ईट बोलते हैं तो इकार का आगम होता है और वलादि प्रत्यय के आगे होता है। तो आप अभी देखिए, यदि पा धातु लेते हैं, पा पिबती, पा और लृट लकार का प्रत्यय है स्यतासी लुटो हो,
तो पा, स्य और ती, यहां पर आपको इकार नहीं मिलेगा, क्योंकि पा धातु है वो अनिट धातु है। परंतु भविष्यति वो आपको इकार दिखेगा, आपको गमिष्यति भविष्यति उसमें इकार दिखेगा। वयम इकारस्य दर्शनम कर्तुम शक्नुमः यतोहि धातुः अपि सेट अस्ति, प्रत्ययो अपि सेट अस्ति। Unless both pratyaya and dhatus are set, that means both are supporting the agama of ikara or idagama, then only we can add the ikara. Otherwise not. Either of them are not willing to take ikara, we cannot have effect the ikara. Okay? So we will discuss further on when we'll take the idagama. अभवत ततामन सतम त अम व म प्रत्यय त ताम अंत, बेसिकली दिस इज एन अंत, संयोगान्तस्य लोपः इत्यनेन तकारस्य अंतिम तकारस्य लोपः, सो अन एव अवशिष्यते। अभवन, अभवः, यहाँ पर सकार का रुत्व विसर्ग करके होगा अभवः होगा, लोट लकार में नहीं। यहाँ पर आपको विसर्ग दिखता है अभवः। अभवा, अभवतम, अभवत, अभवम, अभवाव, अभवाम। सेम यहाँ पर अतो गुणे, यहाँ पर अतो दीर्घो, यही। Mahodaya, Shamitam, can you just explain this thing? First thing, this Which one? The abhava adhikam, the takara lakarasya, what changes it was, no? Abhavatam. So this is the tatam an, satam ta, am vama, ede pratyayah santi, khalu, lang lakarasya pratyayah. So I am just adding this akara, that I have added the agama of akara because it is an haladi anga. At agama. Abhava, abhava is common now. Astu. So tatam an, abhavat, abhavatam. And basically अन जब हम लोग ने लंग आदेश का हम लोग ने सूत्र देखे थे, तो यहाँ पर अंत ही रहता है, परंतु जब उसके धातु के साथ जोड़ते हैं तो अभवंत होता है। तो यहाँ पर एक सूत्र आता है संयोगान्तस्य लोपः, तो संयोग के अंत में जो वर्ण हो उसका लोप हो जाता है, तो अभवन। जो आपको प्रत्यय है वो अंत ही है प्रत्यय, जो अंत सूत्र से अंत ही प्रत्यय आएगा। परंतु जब धातु के साथ में आप रूप बनाएंगे तब जो अभवंत बनेगा उसमें संयोग है, संयोग अंतस्य लोप सूत्र से अंतिम तकार का लोप होगा, तो अभवन होगा। अब अभवस सतम त सकार का अभवस होगा सबसे पहले। अभवस ये पदांत हो गया। सस जुशो रू हम लोग सब बोलते हैं माइंड में, बट ये हमेशा माइंड रखिए जो पदांत सकार को रुत्व होता है, कीप दिस ऑलवेज इन द माइंड। अपदांत सकार को रुत्व नहीं होता, पदांत सकार है। पदांते यदा सकार अस्ति तस्य रुत्व तथा विसर्गः भवति। अत्र अभवस् इति सकारः अस्ति, पदांत अस्ति, अभवस् इति पदांत अस्ति, तस्य अन्ते सकार विद्यते, तस्य सकारस्य ससजुषोरु इत्यस्य रुत्व आदेश कृत एन खरवसानयो विसर्जनीयस्य इत्यनेन रुत्व इत्यस्य विसर्गः कृतः। जैसे हम लोग राम शब्द की विभक्ति लेते हैं, राम प्रथम पुरुष एक वचन, राम एंड सु। सबसे पहले सु जो प्रत्यय है उसको हम लोग सु का जो अनुनासिक अच्छ है उसकी संज्ञा कर लेते हैं, तो रामस बचा, खाली ऐड करना है राम और स। अब रामस हो गया, तो रामस क्या है, ये एक पद है। पहले राम जो था वो पद नहीं था, अब जो उसको सु जो विभक्ति सु प्रत्यय ऐड किया तो रामस वो एक पद बन गया। अब पदांत सकार को अब हम लोग
उसको रुत्व विसर्ग करके रामः कर सकते हैं, उसके पहले नहीं कर सकते। महोदय, तो एक स्टेप होगा इसमें, अभवस करके एक स्टेप होगा। हाँ, अभवस, अभवस ही है, अभवस। उसके बाद में अभवरु, अभवरु में से भी आप अभवरु, उसका इत संज्ञा खरवसाने करिए। और नहीं, विसर्जनीय। पहले इत संज्ञा करिए अभवरु की, फिर अभवर होगा, और अभवर में खरवसानयो विसर्जनीय से अभवः होगा। धन्यवाद। ये सब क्लियर है अभी तक? नाउ विधिलिंग रूपाणी। इत इताम इयुः, इहि इतम इत, इयम इव इम। कुछ नहीं करना है, सिर्फ गुणादेश करना है आद गुण सूत्र से। अत्र भव इत भवेत, भवेताम, भवेयुः। अत्र इस है, बेसिकली हम लोग नो इस यही कर देते हैं, भवेहे, भवेतम, भवेत, भवेयम, भवेव, भवेम। मैंने कुछ नहीं किया, केवल जो है अकार और इकार का गुणादेश किया, गुण संधि किया। भवेत, भवेताम, भवेयुः, भवेहे, भवेतम, भवेत, भवेयम, भवेव, भवेम। इससे जब आपको प्रक्रिया याद होगी तो आपको लकार के रूप याद करने की जरूरत नहीं पड़ेगी। आप बैठाते जाइए और अपने आप लकार बनते जाएंगे, सूत्र बैठते जाएंगे। That is why I told, once you know the prakriya, you will have the knowledge of 1700 dhatus. Doubt, sir. Here, this, because you said the agama comes in the before the artuttama picha and midyanchada tatparaha. What is the difference between these two? अच्छा, चलिए, आठ उत्तम से पीछे तो टित आगम है, 8 है, तो टित Right. आगम है, मैंने आगे किया। Correct. अब मिदचोन्त्यात् परः कुत्र आगच्छति? On the only इदं नहीं, इदि तो नुम धातु हो, इदि आप तो याद नुम करिए, धातोः, इदि धातुः उसमें नुमागम है। अंतिम अच परे, हाँ अंतिम अच परे नुगागम भवति। हाँ, तुम ये नुमागम अस्ति, कीदृशः अयम् आगमः? तत्र मकारस्य संज्ञा जाता खलु, तर्हि मितागमः। हाँ हाँ, तो मिद कुतः कुत्र स्थाप्यते? अंतिम अचः परे। आं महोदय। तर्हि अत्र यदा वयं वदि इति धातुं स्वीकुर्मः, आम्, वदि तत्र इत् संज्ञा भवति, अनुनासिक इकारस्य इत् संज्ञा जाता, वद एव अवशिष्यते। आम्, इदानीं यदा वयं सत्वादि कार्याणि कुर्मः तर्हि अस्मिन् अत्यसूत्रस्य प्रसक्तिः भवति, आम्, मिदचोन्त्यात् परः नुमागमः। यस्। तर्हि अत्र वद धातु अस्ति, वकार, अकार, दकार। आम्, एकमेव वकारोत्तर अकारः, एकमेव अत्र स्वरः अस्ति। आम्, तस्मात् अनन्तरमेव तस्य नकारः स्थाप्यते। आम्, तर्हि वन्द एव रूपं भवति। करेक्ट्। अहं किञ्चित् मम क्लेशः अस्ति। इदानीं भवान् उक्तवान् भवानी इन् भव प्रत्ययस्य दिस् अभव। there is, so you are confusing between the abhava kutra agachati, lang lakare, lung lakare and lung lakare. Correct. Ani, there it is coming. Ani is a ad uttamasya pitch. There is ani ava ama. There is no midagama. There is odd art agama. Correct. You have, these are two different sutras. One is lang lung rang shvaduddataha at uddataha. Correct. That happens in the haladi dhatu belonging to either lang lakara, rung lakara and lung lakara. Yes, right. So if it is a haladi, there is an atagama. If it is an ajari, there is an atagama.
Okay, right. Same art is the same, but atra art agamah kutra kriyate. In the lot lakara art uttamasya pitcha iti agamah pratyayabhyah kriyate. ये प्रत्यय को किया गया है उत्तम, और ये लंग लुंग शु उदात है वो अंग को किया है, इसीलिए वो अंग के आगे बैठता है, भव के जगह पर अभव हो जाता है. Right, clear. Mahodaya, where you are telling in the pratyaya the adesha happens? प्रत्ययादेशा मैं No. You were explaining to him just now the last line. That part I missed when you were explaining. Art uttamasya pitcha. So this art agamah uttam purushasya pratyayeshu vidhanam kriyate. So that is why it is the a is placed before the pratyaya itself and not the anga. So this is ani avo ama. It is not abhavani abhavama. It's not like that. Pratyaya ani ava ama, and bhava is the anga. Bhavani bhavava bhavama. Astu. You have to keep this in mind where it has been given the adesha, to the anga, to the pratyaya, and it will be placed the before or the after accordingly. अब छेच सूत्र लीजिए. छेच सूत्र हम लोग तुगागम संधि करते हैं, व्यंजन संधि. उसमें छेच सूत्र छकार को हुआ तो उसमें चकार उसके आगे आगे में बैठता है. उसमें बेसिकली तकार बैठता है. तकार को जब छकार के साथ में हम लोग चुत्व करते हैं तो चकार आएगा. परशु छिन्नहा, परशु प्लस छिन्नहा, तो जब साथ में हम लोग संधि करेंगे परशु च छिन्नहा, परशु छिन्नहा. आदौ ह्रस्व स्वर अस्ति, तस्मात् अनन्तरं छकार अस्ति, केवलं छकार छेच. तर्हि यदा संधि क्रियते चेत् तत्र अनयोः मध्ये तकारस्य आगमः भवति. अत्र पश्यतु तुक् आगमः अस्ति, कित् आगमः. सो ये आगम किसको किया है? ये जो ह्रस्व स्वर है, परशु में जो ह्रस्व स्वर है उसको है आगम. तो वो परशु के बाद बैठेगा तकार. परशु प्लस त प्लस छ, और बाद में चुत्व संधि से चकार हो जाएगा तकार का. यू हैव टू कीप दिस व्हेन आदेश कुत्र विधीयते. प्रत्यय को, अंग को या पर्टिकुलर स्वर को. ठीक है. समर्थ अवगन्तुं शक्नोति वा? छायाजी आप? आं महोदय. शंका अस्ति चेत पृच्छन्तु कृपया. नेक्स्ट टाइम क्वेश्चन पूछेंगे तो बाद में ये नहीं बोलेगा मुझे याद नहीं है. तर्हि भू धातो चतुर्षु लकारेषु रूपाणि अस्माभिः सिद्धानि. एतेषु कापि शंका अस्ति वा? ध्यान से सोचिए, कोई भी शंका हो तो पूछे. तो इसके बाद में हम एक एध धातु लेते हैं, आत्मनेपदी. ठीक है. इसमें नहीं है ना, आगे बढ़ूं मैं? महोदय आगे बढ़िए. एध एध वृद्धौ इति धातु. आप सबसे पहले इसको देखिए शांति से, कैसा धातु है, चिन्ह कैसा है उसमें. अनुदात्त अस्ति. एध अनुदात्त अस्ति. अत्र तो रूप कैसा होना चाहिए? कौन से प्रत्यय लगेंगे? अनुदात्तंगित आत्मनेपदम. अनुदात्तंगित आत्मनेपदम. यदि ध्यान से देखिए, यदि स्वर का साइन किया हुआ है, यदि स्वरित होगा तो ऊपर में ऐसे करके डबल मार्क या सिंगल मार्क होगा, तो आपको समझ में आना चाहिए कि ये उभयपदी है. और कुछ भी मार्क नहीं किया है तो उदात्त है, उसमें परस्मैपदी, शेषात् परस्मैपदम. ठीक है.
इसीलिए मैं मार्क करके आपको दिखा रहा हूं ये। एध इति वृद्धौ यद यदा अत्र अकारस्य अनुनासिकस्य अकारस्य इति संज्ञा क्रियते। अयम् अकारः कीदृशः अकारः? अनुदात्त अकारः। अनेन कीदृशः प्रत्ययः स प्राप्नोति? आत्मनेपदिनः प्रत्ययः। अनुदात्तंगित आत्मनेपदम। अब उसके जगह पर हम लोग शिंग धातु लेते हैं, डिंग धातु लेते हैं, तो उसमें स्वर की इत संज्ञा नहीं हुई, इसमें केवल घकार की इत संज्ञा हुई। तो शिंग डिंग दोनों जैसे डयते और शेते दोनों में आत्मनेपदी आएगा। गीत धातु है। अभी चलिए कोई हेल्प करिए, एक एक करके बोलते जाइए सूत्र। मैं नहीं कुछ बोल रहा हूँ, एक एक करके बोलिए क्या क्या होना चाहिए। प्रथमं अनुदात्तंगित आत्मनेपदम। Second condition is here it is अनुनासिक अकारः अस्ति, तदेव इत् संज्ञा अनुनासिक अकारस्य इत् संज्ञा भवति। सूत्राणि वदतु। आदौ प्रथमं सूत्रं किम् स्यात्? अनुदात्तंगित आत्मनेपदं न धातु संज्ञा करोतु। भुवादयो धातवः। When you do the bhuvaadayo dhatu or the dhatu sanya, then only you can get into the what do you say, it sanya as well as satvadi karyam. Otherwise you cannot do it. In the bhuvaadayo dhatavah, you will check whether ed dhatu is falling in the defined list of upadesik dhatus. Is that? Yes. If it is Panini has told approximately 2000 dhatus. Yes, sir. If it is belongs to that dhatu or that list of dhatus, it is upadeshik dhatu. That will be verified. That will be verified here in this sutram. And had it been a sanadantya dhatavaha, so it will not have that particular it sanya. Okay. Because the dhatu changes. It is no longer upadeshe ach anunasik it atra upadesh avasthayam to nasti. Katham upadeshe ach anunasik it kartum shaknumaha. Sanadi dhatavah santi teshu kapi it sanya na bhavati. And this belongs to the adadi gana, isn't it, Mahodaya? Edam is adadi. No, edavruddhyo bhavadi dadam. Adi मैं अभी भवादी गण का ही धातु लेता हूँ, तो आप वो अदंत अंगी होंगे, वो चिंता मत करिए। So bhuvaadayo dhatavah first step. But to check the bhuvad dhatavah, we need to understand, we need to have comprehensive knowledge of 1930 dhatus. No, yes, you should know at least which gana it belongs, but after sometimes you have an idea कि भाई इसका रूप है तो कौन से धातु में होना चाहिए। Yes, okay. That knowledge has to be, we need to have. Yes. And then upadeshe janunasika it anunasika akarasya it sangya bhavati. Tat karne tasya lopah abhi bhavati. And then because it's anudatta tongue, it becomes anudatingita atmane padaru lakaraha swikaraniya. Tatra. This is atmanepadi pratyayah swikarniyah. Atmanepadi pratyayah swikarniyah. Atmanepadi pratyayah tam anta no ek minute. Te tah ante se tah te ante. एक निमिषम when you are te ite dve evahe mage. What I told you first, direct is cannot be applied. You cannot apply the pratyaya directly. So after doing the itsanya, for example, wait, listen to me. Edha plus lat. First is the lat or the lakara. Then lakarasya sthane tiptasji siptasta mipasmas tatancha tha satam dhvam itvai mahing. Eteshu pratyeshu bhavatyah vivaksha ka. It is svikritya idanim
आत्मनेपदी अथवा परस्मैपदी प्रत्ययान् स्थापयतु. अस्तु. So this is common, whether it is Atmanepadi or Parasmepadi, you have to write lat, for example, lat, and lasya sthane tiptas ji siptas. You have to write 18 pratyayas, tiptas ji siptas or the pratyayas, and out of these pratyayas, what you are selecting is your choice. See, I want, for example, niya prapane nayati, I have to say Atmanepadi. So I will take ta. Why I will take tip? So, but I have to write all 18 pratyayas because it is a sutra. I am writing a sutra. So, you have to write tiptasji siptastha. Siptastha mipvasmas ta atam ja tas atam dvam itvahi mahing. Is the rupam. So I have to go to Atmanepadam Svikarniyam idanim. So it becomes ta atam ja. Ta. Let us type one only. प्रथम पुरुष एक वचन स्वीकरोतु. एध प्लस त. एद अधिकम त. एध प्लस त. इदानीम् अग्रे. इदानीं कार्तिकेय महोदय वदति. महोदय एध इतः पूर्वं actually उपदेश जिम्नास्टिक of that there are 4 points in the it sangna. After doing it sangna, dhatu it sangna, there are 4 methods. After doing the 4, then you have to do sattva karya. After finishing for sattva karya, whatever dhatu you get, on which you need to apply all these things. This is a procedure. And then here is edha plus, now edha plus lat. No, she has told me edha plus tiptasji paryantam agacchati. Amodia. Idanim edha plus ta svikrutam. Edha Atmane. Edha plus ta. But ta is the ta rupam is again pratyad rupam is te. Edha plus te. तो केन वदतु केन सूत्रेण भवति? edha plus te. Edhate. No. तिता आत्मने पदानां तेरे. तो मध्ये मध्ये अहं पृच्छामि यतोहि अस्माकं प्रत्ययादेशः जातः, परन्तु भवन्तः सर्वे पठन्ति न वा इति अपि मया ज्ञातव्यं भवति. एधते एधा प्लस ते एधते. इदानीम् अग्रे कर्तरिवाच्य अस्ति. महोदय एधा प्लस ते एधते एधेते. No, you have not yet started the prakriya. No. Status prakriya. क्षम्यतां महोदय. एधा प्लस ते, right? Plus न महोदय टित् अस्ति खलु. कर्तरि शब्द. टित् आत्मने कर्तरि शब्दं. कर्तरि शब्द. एधा plus शब्द plus te. Then it loses the ikara and it becomes only te. Edate. No. Edha plus shab plus te. Okay. Edha plus shab plus te. Now since it is a edha is shab is pit pratyaya, it affects gunakaryam there. So kutra agacchati? So angasya prathama edha. Vadatu agre. So edha see edha plus edha it comes plus t. Shall I write here? No, not required. I'll explain. Edha plus shab plus t. Edha, that shab becomes the a. Edha plus te. Now since a is again a pit pratyaya, it can affect gunakaryam. Therefore edha becomes edhe. No. Padmavati Bhagini. Idanim mastu. No, tit atmane pade tere. Tit atmane pade tere. Tit atmane pade tere is again. So they because of the tit atmane pade tere, it does the edh becomes edhe. So you have to first make the anga karyam. First do the anga. Yes, sir. Bhavan uktavan yes shapah karanena guna bhavati. एध कीदृशः धातुः अस्ति? धातुः अस्ति वा?
इगन्ताङ्गम् अस्ति वा? इगन्ताङ्गस्थं नास्ति, तर्हि एधे केन कारणेन आगच्छति? न आगच्छति, क्षम्यताम्। तर्हि सार्वधातुक आर्धधातुकयोः इति इत्यस्य प्रसक्तिः नास्ति अत्र। नास्ति, आं महोदय, करेक्ट्। अत्र पुगन्तलघुपदस्य च प्रसक्तिः अस्ति वा? पुगन्तलघुपदस्य किं करोति इदं सूत्रं, किं कार्यं करोति? पुगन्त उपपदस्य गुणकार्यं करोति। कस्य गुणकार्यं करोति? अङ्गस्य गुणकार्यं करोति। अङ्गस्य न, उपधायाः गुणकार्यं करोति। उपधायां स्थितस्य ह्रस्व इक्वर्णस्य गुणकार्यं। आं महोदय, ह्रस्व इक्वर्णस्य गुणकार्यं। तत्र एध इति अस्ति, तत्र ह्रस्वैक अस्ति वा? अभी आप एध में फोकस करिए, अभी एधते में मत जाइए। एध अस्मिन् उपधा का? उपधा नास्ति महोदय। उपधा तो अस्ति एव। ढकार के आगे में क्या है? सर ये है, क्षम्यतां, ये है। ए है ना, तो ये लघुइक है। करेक्ट। लघुइक अस्ति वा? लघुइक अस्ति महोदय, अस्ति अस्ति। पुनः क्षम्यतां, ये इति दीर्घ, क्षम्यतां, दीर्घ है, क्षम्यतां, दीर्घ। तर्हि एजन्त एच् वर्णः अस्ति खलु? आं महोदय, करेक्ट्, एच् वर्णः, करेक्ट्। तर्हि अत्र गुणवृद्धिः न भवति। करेक्ट्, गुणवृद्धिः न भवति। पुगन्तलघुपदस्य अपि प्रसक्तिः नास्ति, सार्वधातुकार्धधातुकयोः अपि प्रसक्तिः नास्ति। आम्। तर्हि केवलं वर्णकार्यम्। एध प्लस् अ एध इति अदन्तस्य अङ्गस्य निर्माणम्। एध अदन्तस्य अङ्गस्य निर्माणम्। इदानीं ते इति प्रत्ययः अस्ति। आम्। तर्हि वदतु आदौ अग्रे। एधते, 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 एधेते, एधेते, एधन्ते। न, भवन्तः यदा भवतः मनसि प्रत्ययानां रूपाणि मनसि सन्ति इत्यादि न, प्रत्ययान् वदतु आदौ। ते इते अन्ते, से इते द्वे, ये वहे महे। इदानीं वदतु कथम् आगच्छति? एधे प्लस् ते, एधते। एध प्लस् थे, एधते। एधते, एध प्लस् इते, इते, ते इते, एध प्लस् इते, एधेते। कथं, किं कार्यम् अभवत्? एधा प्लस् इते किं कार्यम् अभवत्? एधा गुणकार्यम् अभवत् महोदय। एधेते, एधेते, एधेते। इदानीं गुणसन्धिः भवति। गुणसन्धिः, अत्र गुणसन्धिः आगच्छति, प्रसक्ति। इदानीं तत् एध प्लस् अन्ते, एधा प्लस् अन्ते, एधन्ते। तत्र what is it? अदेङ्गुणः सूत्रः आगच्छति। नो अतो गुणे पररूप आदेश। अतो गुणे सूत्रकारणेन दीर्घ अकारं न आगच्छति। तर्हि ते, एध, एधे, एधेते, एधन्ते, एधते, एधेते, एधन्ते। इदानीं सुधा भगिनी मध्यम पुरुषे करोतु कृपया। एध इति अङ्गमस्ति, मध्यम पुरुष आत्मनेपदी। अनम्यूट भूत्वा वदतु। सुधा भगिनी श्रूयते वा? Namaste. I didn't hear my name. Sorry. मध्यम पुरुष आत्मनेपदी। एदते, एदैते, एदन्ते, एदसे। रूपाणि तो मनसि सन्ति एव, परन्तु कथम् आगच्छति? एदसे हम रूप पहले बोल रहे हैं। ओके, ठीक है। एदसे, तो we need to come from एद to एदसे। ये ते इते अन्ते,
से इते द्वे सो एद से सो अकार अपि अस्ति बिकॉज इट्स अ कर्तरी शप् सो सो एधः भवति एद धातु एधः भवति अङ्गकार्यस्य and then te se is added and एदसे se bhavati. देन मध्यम पुरुषे मध्यम पुरुष और बाकी दोनों हाँ एद से एदे ते ते से इथे सो इथे एद ई आ और ई becomes ए एधे ते आ और ई बिकम्स ए नहीं, कैसे कैसे हुआ बोलिए। गुण हुआ हाँ वो कौन बोलेगा, तो वो बोलना एधेते हाँ एध- एधेते एदद्वे द्वे होता है वो एदद्वे हो जाता है उत्तम पुरुष नहीं, उत्तम पुरुष का किसी और को देता हूँ। हाँ धन्यवाद। समर्थ प्रयत्न करो दिवा। उत्तम पुरुष आत्मनेपदी एध इति अंगम एध इति अंगम एध प्लस एकार एध प्लस एधे भवति अतो गुणे अधे एधे भवति एधावहे इति अंगम आकार एधा दीर्घ अतो दीर्घो यई एधावहे एधामहे। उत्तमम, धन्यवाद। उत्तम। ऐसे ऐसे याद रखिए, कैसे याद रखता है फटाफट। उत्तमम्। इदानीं लोट् लकारस्य प्रयत्नं कः करोति? प्राजक्ता भगिनी प्रयत्नं करोति वा? मनसि सन्ति प्रत्ययाः? अहं सिद्धा नास्मि। तर्हि का सिद्धा अस्ति सा एव प्रयत्नं करोतु। भवानी भगिनी कुत्र गच्छति? Which धातु महोदय? एद धातु लोट् लकार। एद अङ्गः एत एद प्लस ताम एदताम ईताम महोदय एद प्लस ईताम एदेताम गुणं भवति गुणसन्धि भवति सो एदेताम एद प्लस अन्त एदन्त भवति अधो अधो गुणः अतौ गुणे इत सूत्रेण एतो एता एदेन एधन्ताम् एदन्तः ताम् इताम् अन्ताम् ताम् इताम् अन्ताम् इति प्रत्ययः। एध अधिकम् अन्ताम् अतो गुणे इत्यनेन अनयोः मध्ये एक पूर्व पररूप आदेशः भवति। धकारोत्तर अकार अस्ति, प्राजक्त भगिनी शृणोतु। धकारोत्तर अकार अस्ति, अत्र प्रत्ययः अपि अकारादि प्रत्ययः। सो दोनों में क्या होगा, दोनों जगह पर अकार है तो सवर्ण दीर्घ संधि हो सकती थी, है ना। ए धानते भी हो सकती थी, लेकिन उसको बांध करके पररूप संधि हुआ है। अतो अतो गुणे से पररूप संधि है। ये और ये इसका आकार के जगह पर पररूप में जो है वो। अब इसके जगह पर यदि आकार के जगह पर जो बाद में है वो एकार भी होगा अथवा ओकार भी होगा तो वही आएगा। मतलब मतलब ह्रस्व आकार के बाद में यदि गुण वर्ण कोई भी आएगा, गुण वर्ण अकार एकार ओकार, तो जो भी आएगा तीनों में से वो ही वर्ण आदेश होगा।
यहाँ पर सिर्फ अकार दिख रहा है हम लोग को, लेकिन बाद में आगे भी एकार और उकार भी आएगा। ठीक है। इदानीम स्व इथाम ध्वम, एद प्लस एद अधिकम स्व becomes एदस्व, एद प्लस ईताम गुण इथाम इथाम इताम एदेताम गुणसंधि भवति, एद प्लस ध्वम एदध्वम। इदानीं हिना भगिनी प्रयत्नं करोति वा? आम्। लोट् लकारे ए आवहे आमहे, ऐ आवहै आमहै, ऐ आवहे आमहे, तो एदै एधावहे एधामहे। हाँ, तो बोलिए सूत्र क्या लगा इसमें? एदै तो वृद्धि रेचि, एदावहे अकसवर्ण दीर्घः, एधामहे अकसवर्ण दीर्घः। उत्तम, धन्यवाद। अब यहाँ देखिए अकारादि धातु है, अकारादि नहीं अजादि धातु है, तो यहाँ पर लंग लंग शुद्ध जो हम लोग अटका आगम करते थे उसके जगह पर आड अजादि नाम सूत्र से आट का आगम होगा, तो आ आएगा, अ नहीं आएगा। महोदय क्षम्यताम्, can you just explain that ed plus swa, that rupam? एधस्व स्व इथाम ध्वम इति the pratyaya, edha and swa just adding the nothing doing, no work is there. एधस्व। अस्तु महोदय। तो आड अजादि नाम, सो इति सूत्रेण आकारस्य आगमः भवति। अजादि धातु अस्ति, अजादि अंग टू बी प्रिसाइज, तस्मात् पूर्वम् आकारः तिष्ठति आगत्य, एंड आटस्य इति सूत्रेण वृद्धिः भवति, अनयोः मध्ये वृद्धिरादेशः भवति। सो आ प्लस एध ऐध, आ प्लस एध ऐध, वैसे भी वृद्धि होती, वृद्धि रेचि से वृद्धि नहीं होगी यहाँ पर, यहाँ आटश्च सूत्र से वृद्धि होगी। तो देखिए आ प्लस एध ऐधत, आ प्लस एध इताम, त इताम अंत, ये प्रत्यय है। ऐधेताम ऐधंत, ये दोनों के बीच में वृद्धि हुई आटश्च से, सूत्र याद रखिए आटश्च, वृद्धि रेचि नहीं है यहाँ पर। ऐधंत, सिमिलरली ऐधथाः ऐधेथाम ऐधध्वम, अनयोः मध्ये गुणसंधि भवति, एध इथाम ऐधत्थाम ऐधेथाम ऐधध्वम। ऐधे, अत्र धकार धकारोत्तर अकार अस्ति, तस्मादनन्तरम् इकार अस्ति। ऐधे एधावहि अतो दीर्घो ययि, एधामहि अतो दीर्घो ययि। अत्र वकारादि मकारादि प्रत्यय अस्ति खलु? महोदय, so first art uttama picture, correct? No, I'm feeling something wrong. No, art uttamasya picture is not coming here. This is a lung lakara. Okay. Art uttamasya picture comes in the lot lakara. Astu. So atra art no ad ajadinam. This is sutra because this is an ajadi dhatu. So ad ajadinam sutrena atah iti agamah kriyate.
अस्तु देन् द गुणकार्यं भवति हा वृद्धिकार्यं भवति क्षम्यताम् तत्र आतश्च इति सूत्रेण वृद्धिकार्यं भवति Mahoday, I have another very basic question, Shamyata. हाँ Suddenly I got confused. Aden gunaha is the gunasutram asti खलु? अदेन गुणः किं करोति के गुणवर्णाः सन्ति ते दर्शयति अत एङ् अ ए and o are गुणवर्णाः Oh, it only tells about gunavarna. tells there is a संज्ञा वर्ण and आद गुणः is a सूत्रिम आकारे परे यदा गुणवर्णः इक वर्णः सवर्ण सन्ति चरि गुण भवति अस्तु आद गुणः सूत्रणं गुणकार्यं गुणसन्धि करोति अतो गुणः अस्ति चेत् ह्रस्व पररूप सन्धि अतो गुणे गुणे इस् हाँ सप्तमी अतो इत्युक्ते व्हाट अतः गुणे दिस इज अगेन अ विसर्ग संधि अतः गुणे तर्हि अतः इत्युक्ते यदा ह्रस्वत् अकारे परे यदा कोऽपि गुणवर्णः भवति तर्हि अनयोः मध्ये पररूप एकादेशः भवति अस्तु So this a plus etha plus anta, there the ato gune is applicable, right? which one A plus etha plus anta. yes in down little down, sir. दन्ते Yeah, yes sir. A plus etha plus anta. अत्र हाँ अन्त धकार तथा अन्त एधन्त इत्युक्ते अतो गुणे भवति परन्तु अत्र वृद्धि भवति ऐधन्त प्रथमं वृद्धि अनन्तरं अतो गुणे समर्थ अवगम्यते वा आं महोदय कुत्रापि शङ्का अस्ति चेत् पृच्छतु खलु यथा वही अतो गुणे यही सर अतो गुणे यही which one यथा अतो वही दीर्घो यही अतो दीर्घो यही यस मया पुनः एकः सन्देहः मया न मम पुनः एकः सन्देहः अस्ति टु स्टाप् द गुणकार्यम् अभवादसूत्रं किं महोदय फॉर गुण किङ्गति च महोदय किङ्गति च I'll look into that. अस्तु no you don't have to look into it you ask what is the problem no how to no the sutram that defines the no karyam should not be done no why it's first you have to understand then if the guna karyam happens when there is a pit pratyaya we have identified 14 pit pratyayas including shap so after that 14 pratyayas all pratyayas are non pit pratyayas अथवा अपित pratyayas and सार्वधातुकम अपित इति सूत्रेण सर्वे ङित्वद् भवति and किङति च इति सूत्रेण गुणवृद्धेः निषेधः this is the step अस्तु so this eth plus a plus vahi etha vahi this ato guna yahi because that does yeah this is the what is जैसे लास्ट में भी आपको कंफ्यूजन हुआ था मैंने एध का जो आकार था उसको मैंने दीर्घ आकार किया ये अंग का कार्यम है ठीक है वही में ही चेंज नहीं हुआ है आपका लास्ट में भी वही मैं सुन रहा था आपको यही प्रॉब्लम आ रहा था कि ये आ कहाँ से आया मैंने आ वही की जगह पर लिखा था तो एध और आ मतलब एध में जो अंतिम आकार था जो शब का आकार था वो शब का आकार को मैंने आ किया उसको आकार हटा के आकार किया इसीलिए मैंने उसको सेपरेट किया और वही के बीच में गैप रख दिया तो आपको कंफ्यूजन नहीं हो इतोपि महोदय अतो दीर्घो भवति किल सा पुनः पुनः गुण एव वदति अतो दीर्घो यही सः तु पुनः पुनः सम्भ्रमेण वदति गुण इति एव यही आगच्छति चेत् दीर्घमेव भवति किल यही मध्ये गुणः न भवति अत्र साधारण रूपेण वकारादि मकारादि प्रत्ययाः परे यदा सन्ति चेत् प्रत्ययः देन् अङ्गस्य दीर्घः भवति
प्रसिद्ध नास्ति महोदय. एधा plus a plus vahi. Etha is already there. No. That's what dhakara is halant dhakara. It's not including the shapa akara. So in the when we are adding the shapa, so उसमें से अकार ऐड होगा ना धकार के साथ में. धकार है वो ऑलरेडी हलंत है, उसके साथ में आप स्वर जोड़ेंगे शप का तो ए ध होगा. यहाँ पर देखिए हम लोग ए ध लिखे थे, यहाँ पर अत्र पश्यतु ए ध लिखितमस्ति, परंतु अत्र यदा अंगस्य दीर्घ भवति अनेन अकारस्य आकार भवति, अनेन मया आकार सेपरेट कृतम्. एक्चुअली इट इज एधा एवरीवेयर. Correct. And wahi and mahi. Oh, correct. Acha. Edha wahi, edha mahi. Just for to have bifurcation, you put the avahi. Because of the hrasva akara, I have changed it to dirgha akara. I have checked it separately. Therefore, it becomes edha plus a plus vahi. It becomes edha. But you have to keep this in mind that a is not added to the vahi pratyaya. It is added to the anga. Angasya dirgha bhavati. Ato dirgho yai. Ato यदा अदंतांग अस्ति तत्र दीर्घ भवति, आकार भवति, सर्वत्र न भवति. आधा घंटा ढूंढो. अरे भाई, Please unmute yourself, others. Bhagini, please mute yourself, Bhagini. Sir, but sorry, here, mute. okay. I'm not still convinced, sir. Okay. Okay, are you still not convinced? Yes, sir. Because here it is. I got confused because here you mentioned a plus etha plus vahi, right? Here that is what I have tried and explained. Because atra edha, right? Atra edha asmin dhakara asti akara api asti. Correct. That akara has been converted to akara. So how would I show it separately? So I have to say the dhakara separately and akara separately. Got it, sir. Got it. Now so clear. Edha. Right, but it is not affecting the pratyaya vahi and mahi. It is because of the vahi and mahi, vakaradi, makaradi pratyaya, then the anga is got dirgha. Because of the sutra of ato dirgho yai. Got it, sir. Clear, sir. Clear. Vidiling. Ita iyatam iran. Ithaha iyatham ithvam. Iya ivahi imahi. सर्वत्र आद् गुणः इत्यनेन गुणसंज्ञा भवति. एध ईत एधेत एध इयाताम् एधेयाताम् एधेरन् एधेथाः. Basically, we are not changing the pratyaya. It was originally thas, then rutva visarga bhutva edhethaha, edheyatham, edhedhvam, edheya, edhevahi, edhemahi. So I am just doing the gunasandhi everywhere. It's a straightforward gunasandhi. So that's what I'm telling you. Keep the pratyaya in mind and you can immediately start forming the dhatu rupas. Ita, iyatam, iran. Ithaha, iyatham, ithvam. Iya, ivahi, imahi. We are just changing the akara and ikara to the gunasandhi and replacing with a ekara. Edheya, edhevahi, edhemahi. Unmute bhavantu. Maithili Bhagini mute abhavat. Here also, first the vikarana pratyaya has to be added, right? Yeah, we have already added. See, आप ये देखिए, हम लोग सबसे पहले अंग कार्यम क्रिया, अंग कार्य में एध जो धकार था, काली धकार था, वो हलंत था. उसमें हम लोग ने शप का आकार मिला करके उसको अंग बनाया, ए ध.
Now This is inclusive of shapa. Edha and vikran. Now akarottara ye pratyayah santi teshu vayam kim kartavyam iti vayam pashyamah. Astu Mahodaya, avagatam. Suddenly I forgot that step. Sort of I got lost in that step, I was wondering. Okay. I understand it is 1.5 hour class, so the mind gets disturbed after 15-20 minutes or maximum half an hour. But I'm still continuing for 1.5 hour, and I'm very much grateful to you that you are still sitting and listening to me. Mahodaya, please. We are grateful you are having lots of patience in teaching us. Yes. We are trying your patience. Sorry, Shamita. No, it's okay. I'm very happy to teach you. Anyone has any doubt? So we have completed one more dhatu, which is an Atmanepadi Rupam, all 4 pratyaya, all 4 Sardhatu Lakaras. Lat, lot, lang, and within. Acho dirgho yai ato dirgho yai. Ato dirgho yai yai yado which are the pratyaya? Yeah. साधारण रूप से वकार और मकार आदि प्रत्यय आते हैं, लेकिन यह प्रत्याहार कहाँ से शुरू होता है? हकार, जैसे हयवरट माहेश्वर सूत्र से हयवरट है, वहां से यकार से शुरू होता है. हयवरट, लण, यमंगणनम और झभय 4 सूत्र आते हैं. धन्यवाद. I was confused regarding that. So हयवरट का हकार छोड़ दीजिए और यवरट, लण, यमंगणनम और झभय, तो इसमें आपको वकार, मकार, यकार तीनों ही आ गए. धन्यवाद. और किसी का कोई प्रश्न है?